ॐ श्री गणेशाय नमः। ॐ नमो भगवते वासुदेवाय। श्रीकृष्णस्तोत्रम्। वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतेः परम्। राधेशं राधिका प्राणवल्लभं वल्लभीसुतं राधासेवितपादाब्जं राधावक्षस्थलस्थितं राधानुगं राधिकेष्टं राधापहृतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तम्। राधाहृतपद्ममध्ये च वसन्तं सततं शुभं राधासहचरं शश्वद् राधाज्ञापरिपालकम्। ध्यायन्ते योगिनो योगान् सिद्धाः सिद्धेश्वराय यं त्यं ध्यायेत् सततं शुद्धं भगवन्तं सनातनम्। सेवन्ते सततं सन्तो ब्रह्मेश शेषसंज्ञकाः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनम्। निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनम्। यं सृष्टेरादिभूतं च सर्वबीजं परात्परं योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। बीजं नानावताराणां सर्वकारणकारणं वेदावेद्यं वेदबीजं वेदकारणकारणम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। इत्येवमुक्त्वा गन्धर्वः पपात धरणीतले नमाम दण्डवद्भूमौ देवदेवं परात्परम्। इति तेन कृतं स्तोत्रं यः पठेत् प्रयतः शुचिः इहैव जीवन्मुक्तः स परं याति परां गतिम्। हरिभक्तिं हरेर्दास्यं गोलोके च निरामयः पार्षदप्रवरत्वं च लभते नात्र संशयः। इति श्रीनारदपञ्चरात्रे श्रीकृष्णस्तोत्रं सम्पूर्णम्। वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतेः परम्। राधेशं राधिका प्राणवल्लभं वल्लभीसुतं राधासेवितपादाब्जं राधावक्षस्थलस्थितं राधानुगं राधिकेष्टं राधापहृतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तम्। राधाहृतपद्ममध्ये च वसन्तं सततं शुभं राधासहचरं शश्वद् राधाज्ञापरिपालकम्। ध्यायन्ते योगिनो योगान् सिद्धाः सिद्धेश्वराय यं त्यं ध्यायेत् सततं शुद्धं भगवन्तं सनातनम्। सेवन्ते सततं सन्तो ब्रह्मेश शेषसंज्ञकाः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनम्। निर्लिप्तं च निरीहं च परमात्मानमीश्वरं नित्यं सत्यं च परमं भगवन्तं सनातनम्। यं सृष्टेरादिभूतं च सर्वबीजं परात्परम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। बीजं नानावताराणां सर्वकारणकारणम्। वेदावेद्यं वेदबीजं वेदकारणकारणम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। इत्येवमुक्त्वा गन्धर्वः पपात धरणीतले। नमाम दण्डवद्भूमौ देवदेवं परात्परम्। इति तेन कृतं स्तोत्रं यः पठेत् प्रयतः शुचिः। इहैव जीवन्मुक्तः स परं याति परां गतिम्। हरिभक्तिं हरेर्दास्यं गोलोके च निरामयः। पार्षदप्रवरत्वं च लभते नात्र संशयः। इति श्रीनारदपञ्चरात्रे श्रीकृष्णस्तोत्रं सम्पूर्णम्। वन्दे नवघनश्यामं पीतकौशेयवाससं। सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतेः परम्। राधेशं राधिका प्राणवल्लभं वल्लवीसुतं। राधासेवितपादाब्जं राधावक्षस्थलस्थितं। राधानुगं राधिकेष्टं राधापहृतमानसम्। राधाधारं भवाधारं सर्वाधारं नमामि तम्। राधाहृतपद्ममध्ये च वसन्तं सततं शुभम्। राधासहचरं शश्वद् राधाज्ञापरिपालकम्। ध्यायन्ते योगिनो योगान् सिद्धाः सिद्धेश्वराययम्। त्यं ध्यायेत् सततं शुद्धं भगवन्तं सनातनम्। सेवन्ते सततं सन्तो ब्रह्मेश शेषसंज्ञकाः। सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनम्। निर्लिप्तं च निरीहं च परमात्मानमीश्वरम्। नित्यं सत्यं च परमं भगवन्तं सनातनम्। यं सृष्टेरादिभूतं च सर्वबीजं परात्परम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। बीजं नानावताराणां सर्वकारणकारणम्। वेदावेद्यं वेदबीजं वेदकारणकारणम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। इत्येवमुक्त्वा गन्धर्वः पपात धरणीतले। नमाम दण्डवद्भूमौ देवदेवं परात्परम्। इति तेन कृतं स्तोत्रं यः पठेत् प्रयतः शुचिः। इहैव जीवन्मुक्तः स परं याति परां गतिम्। हरिभक्तिं हरेर्दास्यं गोलोके च निरामयः। पार्षदप्रवरत्वं च लभते नात्र संशयः। इति श्रीनारदपञ्चरात्रे श्रीकृष्णस्तोत्रं सम्पूर्णम्। वन्दे नवघनश्यामं पीतकौशेयवाससं। सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतेः परम्। राधेशं राधिका प्राणवल्लभं वल्लवीसुतं। राधासेवितपादाब्जं राधावक्षस्थलस्थितं। राधानुगं राधिकेष्टं राधापहृतमानसम्। राधाधारं भवाधारं सर्वाधारं नमामि तम्। राधाहृतपद्ममध्ये च वसन्तं सततं शुभम्। राधासहचरं शश्वद्राधाज्ञापरिपालकम्। ध्यायन्ते योगिनो योगान् सिद्धाः सिद्धेश्वराय यम्। त्यं ध्यायेत् सततं शुद्धं भगवन्तं सनातनम्। सेवन्ते सततं सन्तो ब्रह्मेश शेषसंज्ञकाः। सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनम्। निर्लिप्तं च निरीहं च परमात्मानमीश्वरम्। नित्यं सत्यं च परमं भगवन्तं सनातनम्। यं सृष्टेरादिभूतं च सर्वबीजं परात्परम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। बीजं नानावताराणां सर्वकारणकारणम्। वेदावेद्यं वेदबीजं वेदकारणकारणम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। इत्येवमुक्त्वा गन्धर्वः पपात धरणीतले। नमाम दण्डवद्भूमौ देवदेवं परात्परम्। इति तेन कृतं स्तोत्रं यः पठेत् प्रयतः शुचिः। इहैव जीवन्मुक्तः स परं याति परां गतिम्। हरिभक्तिं हरेर्दास्यं गोलोके च निरामयः। पार्षदप्रवरत्वं च लभते नात्र संशयः। इति श्रीनारदपञ्चरात्रे श्रीकृष्णस्तोत्रं सम्पूर्णम्। वन्दे नवघनश्यामं पीतकौशेयवाससं। सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतेः परम्। राधेशं राधिकाप्राणवल्लभं वल्लवीसुतं। राधासेवितपादाब्जं राधावक्षस्थलस्थितं। राधानुगं राधिकेष्टं राधापहृतमानसम्। राधाधारं भवाधारं सर्वाधारं नमामि तम्। राधाहृतपद्ममध्ये च वसन्तं सततं शुभम्। राधासहचरं शश्वद्राधाज्ञापरिपालकम्। ध्यायन्ते योगिनो योगान् सिद्धाः सिद्धेश्वराय यम्। त्यं ध्यायेत् सततं शुद्धं भगवन्तं सनातनम्। सेवन्ते सततं सन्तो ब्रह्मेश शेषसंज्ञकाः। सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनम्। निर्लिप्तं च निरीहं च परमात्मानमीश्वरम्। नित्यं सत्यं च परमं भगवन्तं सनातनम्। यं सृष्टेरादिभूतं च सर्वबीजं परात्परम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। बीजं नानावताराणां सर्वकारणकारणम्। वेदावेद्यं वेदबीजं वेदकारणकारणम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। इत्येवमुक्त्वा गन्धर्वः पपात धरणीतले। नमाम दण्डवद्भूमौ देवदेवं परात्परम्। इति तेन कृतं स्तोत्रं यः पठेत् प्रयतः शुचिः। इहैव जीवन्मुक्तः स परं याति परां गतिम्। हरिभक्तिं हरेर्दास्यं गोलोके च निरामयः। पार्षदप्रवरत्वं च लभते नात्र संशयः। इति श्रीनारदपञ्चरात्रे श्रीकृष्णस्तोत्रं सम्पूर्णम्। वन्दे नवघनश्यामं पीतकौशेयवाससं सानन्दं सुन्दरं शुद्धं श्रीकृष्णं प्रकृतेः परम्। राधेशं राधिकाप्राणवल्लभं वल्लवीसुतं राधासेवितपादाब्जं राधावक्षस्थलस्थितं राधानुगं राधिकेष्टं राधापहृतमानसं राधाधारं भवाधारं सर्वाधारं नमामि तम्। राधाहृतपद्ममध्ये च वसन्तं सततं शुभं राधासहचरं शश्वद् राधाज्ञापरिपालकम्। ध्यायन्ते योगिनो योगान् सिद्धाः सिद्धेश्वराय यं त्यं ध्यायेत् सततं शुद्धं भगवन्तं सनातनम्। सेवन्ते सततं सन्तो ब्रह्मेश शेषसंज्ञकाः सेवन्ते निर्गुणं ब्रह्म भगवन्तं सनातनम्। निर्लिप्तं च निरीहं च परमात्मानमीश्वरम् नित्यं सत्यं च परमं भगवन्तं सनातनम्। यं सृष्टेरादिभूतं च सर्वबीजं परात्परम् योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। बीजं नानावताराणां सर्वकारणकारणं वेदावेद्यं वेदबीजं वेदकारणकारणम्। योगिनस्तं प्रपद्यन्ते भगवन्तं सनातनम्। इत्येवमुक्त्वा गन्धर्वः पपात धरणीतले नमाम दण्डवद्भूमौ देवदेवं परात्परम्। इति तेन कृतं स्तोत्रं यः पठेत् प्रयतः शुचिः इहैव जीवन्मुक्तः स परं याति परां गतिम्। हरिभक्तिं हरेर्दास्यं गोलोके च निरामयः पार्षदप्रवरत्वं च लभते नात्र संशयः। इति श्रीनारदपञ्चरात्रे श्रीकृष्णस्तोत्रं सम्पूर्णम्।